పార్టీ పరమేశ్వరులకు మహాశివుడికి అర్ధనారీశ్వరులకు భక్తి శ్రద్ధలతో ప్రార్థించవలసిందిగా మనం చేస్తూ భక్తులందరూ కళ్ళు మూసుకొని పెదాలు మెరపకుండా నిశ్శబ్దంగా మనస వాచ కర్మ శుద్ధిగా బాగుంటుంది మనం తప్పించండి. మాసి చేసి ప్రార్థించినట్టుగా రేపు భగవంతుడు అనుభవించవలసిందిగా పట్టుకున్నాము. ఓం నమః శివాయ. प्रभुं प्राणनादं विभुं विश्वनादं जगन्नाथनादं सदानन्दभाजं भवद्भव्यभूतेश्वरं भूतनादं शिवं शङ्करं शम्भुमीशानमीरे गलेरुण्डमालं तनौ सर्पजालं महाकालकालं गणेशादिपालं जटाजूटगङ्गोत्तरङ्गैरिशल्यं शिवं शङ्करं शम्भुमीशानमीडे मुदामाकरं मण्डलं मण्डयन्तं महामण्डलं भस्मभूषाधरन्तम् अनादिं अपारं महामामरं शिवं शङ्करं शम्भुमीशानमीडे वटादो निवासं महाटटहासं महापापनाशं सदा सुप्रकाशं गिरीशं गणेशं सुरेशं महेशं शिवं शङ्करं शम्भुमीशानमीडे गिरीन्द्रात्मजा संगृहीता तदेहं गिरौ संस्थितं सर्वदा पन्नगेयम् परब्रह्म ब्रह्मादिभिर्वन्द्यमानं शिवं शङ्करं शम्भुमीशानमीडे कपालं त्रिशूलं करभ्यां ददानं पदाम्बोजनं रायकामान्तदानं बलिवर्धमानं सुरानं प्रदानं शिवं शङ्करं शम्भुमीशानमीडे चरच्चन्द्रगात्रं घनानन्दपात्रं त्रिनेत्रं पवित्रं गणेशस्य मित्रम् अपर्णाकलत्रं सदा सच्चरित्रं शिवं शङ्करं शम्भुमीशानमीडे हरं सर्पहारं सीताभूयारं भवं वेदसारं सदा निर्विकारं श्मशाने वसन्तं मनोजं दहन्तं शिवं शङ्करं शम्भुमीशानमीडे स्वयं यः प्रभाते नरशूलपाने पठे स्तोत्ररत्नं विहाप्याप्ररत्नम् सुपुत्रं सुधान्यं सुमित्रं कलत्रं विचित्रस्य माराध्य मोक्षं प्रयाति హలో గురుగారు నమస్తే.